स्थिरभावानां वाप्यस्ति व्यभिचारिता इति यावत् सूर्यादिदृष्टान्तेन अवस्था देशकालानां इत्यादिभिरुदाहृतः। अनुमानस्य अन्यथा अन्यैर्दूषणा प्रविधीयते। अनुमानस्य अपि अत्र अनुमानेन अपि दूषण येषां भर्तृहरिहरतेः वाक्योपदीये यत् लिखितम् अवस्था देशकालानां भेदात् भिन्नासु शक्तिषु भावानाम् अनुमानेन प्रसिद्धिरति दुर्लभा। अनुमानेन भावानां प्रसिद्धिः दुर्लभा वर्तते। दूषणाम् उक्त्वा स्फोटवादः इदानीं स्फोटवादः निरस्यते। शब्दैरर्थाः प्रतीयन्ते सर्वत्रैवं क्व निश्चयः स्फोटात् अर्थप्रतीतिश्चेत् व्यज्यते तैः क्व निर्णयः। सर्वस्मिन् स्थाने सर्वकाले च विद्यमानत्वात् स्फोटस्यापि सर्वदेश्यत्वात् तैः शब्दैः स्फोटस्य अपि निश्चयः केन लभ्यते अर्थात न लभ्यते। स्फोटस्य निश्चयः न लभ्यते इति आशंकते। अयम् अभिप्रायः स्फोटस्तु नित्यः सार्वत्रिकः। वैयाकरणानां मते स्फोटं विहाय परमार्थसत्ता न किमपि तत्त्वान्तरं स्वीक्रियते अद्वैतवादित्वात्। यदि स्फोटाद् भिन्नः कश्चित् पदार्थः स्यात् तदा तं पदार्थम् अर्थप्रतीतिः तं पदार्थस्य अर्थप्रतीतिः स्यात्। प्रतीयमानयोर्भिन्नत्वात् स्फोटाद् अर्थप्रतीतिश्चेत् व्यज्यते तैः क्व निर्णयः। न चेत्थं भवन्मते तस्मात् अर्थः प्रत्यय एव न स्यात् यमर्थं प्रत्याययेत् शब्दः। तस्मात् अर्थः प्रत्यय एव न स्यात् यमर्थं प्रत्याययेत् शब्दः। अस्मन्मते तु एतावता स्फोटवादे यत् शब्दार्थस्य अस्य समाधानम् एवं क्रियते यत् शब्दः व्यज्यमानः कथं श्रूयते सर्वैः? स्फोटाख्यः शब्दः व्यज्यमानः श्रोतॄणां बुद्ध्यादौ अर्थस्फोटं जनयित्वा तस्य पदस्य अर्थं ग्राहयति। अतएव तस्य प्रत्यय प्रतीयमानयोर् ऐक्यं भवति। प्रत्यय प्रतीयमानयोर् भेदः न भवति। अर्थात यम् अर्थम् उद्दिश्य वक्तृणा यः शब्दः उच्चार्यते यश्च तस्य तेन शब्देन श्रोतॄणां बुद्ध्यादौ अर्थस्फोटः जन्यते। किन्तु एतावता व्याकरणमतम् एभ्यः न सत्कृतम्। कथं यतोहि प्रत्यय एव न स्यात् यम् अर्थः प्रत्याययेत् शब्दः। अस्मन्मते तु स एव निर्वृत्तचिद्विभुः आत्मानं प्रत्यय प्रतीयमानादि नानारूपैर् आविष्करोति स्वस्वातन्त्र्येण। अत्र स्वस्वातन्त्र्येण स एव अर्थात् श्रोतॄणां बुद्ध्यादौ वक्तॄणां वाचादौ स्थितः स एव परमात्मा निर्वृत्तचिद्विभुः अर्थात् वेद्यवर्जं चिन्मात्रः भगवान् आत्मानं प्रत्यय प्रतीयमानादि नानारूपैर् आविष्करोति स्वातन्त्र्येण। तस्मात् सर्वं समञ्जसं भवति। अर्थात वैयाकरणे और पुरा यत् नैयायिकानां मते या काचन विसङ्गतयः उक्ता अनेन ता सर्वापि विसङ्गतयः सर्वं निवृत्त चित्यैक्यं भगवतः शिवस्य परमेश्वरस्य सर्वात्मभावं स्वीकृत्य कथं स्वीकृत्य
तत्सर्वं समंजसं भवति, अर्थात न क्वापि विरोधः क्वापि दोषः न समायाति। इदानीम् अग्रे वक्ष्यति भोजनादेरचेष्टत्वे व्यवहार विलोपिता तस्यापि सर्वदेश्यत् अनुमानं न चास्ति इति पक्षाधिर्नोपयुज्यते गोपाल घटिकान्यश्च घटिता न हि असंभवात्। किन्तु भोजनादिकम् अपि स्फोटरूपं शब्द ब्रह्म एव। स्फोटश्च अचेतन इति भोजनादिकम् अप्यचेतनं तेन तत्र चेष्टाभावात् जगद्व्यवहार एव न स्यात्। अस्मन्मते तु स्फोटातिरिक्तम् एका शुभ्रा स्वप्रकाश विमर्शशालिनी सत्ता उरीकर्तव्या। भोजनादिकं स्फोटरूपं शब्द ब्रह्म स्फोटश्च चेतना भोजनम अपि अचेतनम और तेन चेष्टाभावात् जगद व्यवहार एव न स्यात्। ये भोजनादि विधि अपि वर्तते। अन्नं ब्रह्म भोक्ता एव भोज्यरु येषां मते भोक्ता एव भोज्यरूपेण सदा सर्वत्र अवस्थितः। भोक्ता एव ये तत्र कारिकासु वर्तते त्रिषु धामसु यद् भोज्यं भोक्ता यत्र व्यवस्थितः वेते तद् यस्तु भुञ्जानो स भोक्ता नोपलिप्यते। एवं भोजनादिकं भोजनादिरूपेण भोक्ता भोग्य भोजनादि क्रिया भोजनं च त्रिसृषु एव संविदः ये स्फोटातिरिक्तम् एका शुभ्रा सुप्रकाश विमर्शशालिनी सत्ता वर्तते त्रिसृषु व्याप्नुवति तस्याः उरीकारेण सर्वं समाधीयते। तो ये स्फोट इत्यनेन अत्र मन्ये काक्वा उक्तं स्फोट इत्यनेन भोजनमपि न सिद्ध्यते। भोजनादिषु जडेषु अचेष्टेषु चेष्टावर्जितेषु यदि तत्रापि यदि शब्द ब्रह्म एव सर्वं मन्यते तो जगत् व्यवहारलोपः व्यवहारोच्छेदः भविष्यति भवन्मते। तो अनेन वैयाकरणानां स्फोटवादः निरसितम्। किं मन्ये स्थूणानि खननन्यायेन स्वशिष्यान् एव प्रत्याययितुम् एवम् उक्तम्। व्याकरणमतस्य निरासे यत्किमपि वक्तव्यम् आसीत् तत् तृतीये हानिके जातं समापितं। कथं स्पष्टं न वा? जी जी अत्र रामसलाई महाभागेन किमपि वक्तव्यं? जी संपदा अनेन उक्तं यत् सर्वत्रापि भोजनादेर अचेष्टत्वे व्यवहार विलोपिता स्यात्। यदि स्फोटात् अर्थप्रतीतिः स्यात् तो व्यज्यते तेन तस्यापि सर्वदेश्यत्वात् निश्चयः केन लभ्यते। स्फोटस्य प्रतीत्य और तस्य प्रत्यय प्रतीयमानादि नाना रूपैर आविष्कर येषां व्यवहारः स्फोटेन न सिद्ध्यति इति पूर्वम् उक्तं। स्फोटवादेन इत्यर्थः। तत्र भोजनस्य उदाहरणं दीयते यत् किञ्च भोजनादिकमपि स्फुटरूपं शब्दब्रह्म। स्फोटश्च अचेतन स्फोटः जडः मन्यते चैतन्यं वा? चैतन्यं संपदा तत्र ध्वनिसंसर्गः पराभागे स्फोटरूपेण ध्वनिसंसर्गः उपाधिकः इति कृत्वा विवर्तते। हाँ ध्वनिसर्गः उपाधिकः संपदः उपाधिकः किन्तु चैतन्यमेव। वैयाकरण एक दिशमतं किमपि स्यात् तदेव उद्देश्येन खण्डते परमार्थतः इदं मतं नास्ति अनेन अनुद्यते तन्मतं नास्ति एव। उचित एक दिशि स्यात् इमे मन्ये प्राचीन वैयाकरणाः तदेव स्यात् अनेन सम्यक् अनुवादः न क्रियते न क्रियते। सम्यक् अनुवादः न अच्छा नास्ति। 45 श्लोकादारभ्य 64 श्लोकपर्यन्तं पदार्थानां ग्रहणे अनुमानस्य अशक्तत्वं निरूप्य इदानीम् अनुमानस्य अंगभूत पक्षादिकस्य असिद्धि संदर्शयति अनुमानम् इति
यदा अनुमानेन अनुमानमेव ज्ञानस्य साधकं नास्ति तदा पक्षादे कः उपयोगः? पक्षता व्याघाते गोपाल अनुमानं पक्षादिर्नोपयुज्यते गोपाल घटिकान्यस्य घटिता नहीं असंभवात्। गोपालानां गोष्ठे दुग्धं यस्मिन् स्थाप्यते गोपाल घटिका पक्षादि इत्यर्थः गोपाल घटिके इति अभिप्रायः। पुरा गोपालाः गोष्ठे दुग्धं दुग्ध्वा तत् उष्णं कर्तुं गोष्ठे एव खनित्वा तत्र शुष्ककरीशं संस्थाप्य अग्निना सन्दीप्य मृदुभाण्डस्थितं दुग्धं उष्णयन्ति स्म। करीषाद् उत्थितो धूमः तस्मिन् मृण्मये घटे अनवरतं मुहुर्मुहुः पतति स्म। ततश्च बहिर्गच्छति स्म इति अधुनापि यत्र तत्र ग्रामटिकासु द्रष्टुं शक्यते। तेन गोपाल घटिका संस्थेन धूमेन ततो अन्यैश्च घटिता संयुक्ता गोपाल घटिका न संभवति पक्षरूपेण वर्तितुम् इत्यर्थः। न भाण्डे शक्यते धूमः प्रवेष्टुं वह्निवर्जिते तस्माद् वर्णनिकैव परस्य आन्ध्याय कल्पिता। ग्राम घटिका दृष्टान्ते तेन गोपाल घटिका संस्थेन धूमेन ततो अन्यैश्च घटिता संयुक्ता गोपाल घटिका न संभवति पक्षरूपेण वर्तितुम् इत्यर्थः। तत्र हेतुमः असंभवात् अत्र वह्नेरभावात् धूमस्य असंभवात् इत्यर्थः। अयमाशयः आभास वस्तुत्ववादिनां सम्यक् अधिगम्यते किम्? जी। आभास वस्तुत्ववादिनां मते अनाभातो अग्निः अवस्तुः अवस्तुत्वाच्च न स धूमस्य कारणम् इति। तेन धूमाग्न्यौः कार्यकारणाभावाभावे न धूमाग्नेरनुमानं शक्यम्। गोपालघटिका च तदा न पक्षत्वेन स्थातुं शक्या यथा तदैव विवृणोति न भाण्ड इति। न भाण्डे शक्यते धूमः प्रवेष्टुं वह्निवर्जिते भाण्ड अग्निरहिते भाण्डे सदुग्धे मृण्मये पात्रे धूमः प्रवेष्टुं न शक्यते। तस्मात् इयं पूर्वोक्त वर्णनिका कुत्सितवर्णना परस्य मूर्खस्य शैवागमम् अजानतः पुरुषस्य आन्ध्याय जाड्याय एव कल्पिता रचिता वर्तते। गोपाल घटिका न्यायेन अपि अनेन वह्नेरभावात् धूमस्य संभवात् ये सुमन्तव्यं साधितम्। अग्निरहिते भाण्डे सदुग्धे मृण्मये पात्रे धूमः ननु विशेषे अनुमानाभावात् सामान्ये सिद्ध साधनम्। अनुमान कथा कुतः इति वचनात् अनुमानस्य अनुपयोगेन एव ज्ञान इति तत्राह यैः बौद्धैः सामान्ये वह्नित्व सामान्यस्य अनुमितौ सिद्ध साध्यत्व दूषणं मुक्तं। तत्र अयमाशयः धूमेन अग्नेरनुमितौ न वह्नित्वा सामान्यस्य अनुमा तस्य सर्वत्र सत्वात् अनुमानेन च तस्य ज्ञानः संभवात्। तेन वह्नौ पर्वतीयत्वम् अस्ति न वा इति संशीतौ धूमदर्शनात् वह्नेः पर्वतीयत्वस्य एव अनुमितिः तदेव आह अत्र इति। एतावता अधिगतं येषां मते वैयाकरणमतम् और अत्र अग्रे बौद्धमतम् अपि निरस्यते खण्ड्यते। सिद्ध साध्यत्व दोष विषये वह्नि सामान्य ज्ञाने वह्नि सामान्यस्य अनुमितौ सिद्ध साध्यत्व दूषणं मुक्तम्। सिद्ध साध्यत्वं नाम कीदृशं दूषणं भवति? यत् पूर्वमेव सिद्धं तस्य सिद्ध साधनमेव सिद्ध साध्यत्वं। यत् पूर्वमेव सिद्धं तस्य साधनम् एवं तो तादृशं दूषणम् उक्तं। तत्र अयमाशयः धूमेन अग्नेरनुमितौ न वह्नित्व सामान्यस्य अनुमा तस्य सर्वत्र सत्वात् अनुमानेन च तस्य ज्ञानः संभवात्।
तेन वह्नौ पर्वतीयत्वम् अस्ति न वा इति संशीतो धूमदर्शनात् वह्नेः पर्वतीयत्वस्यैव अनुमितिः। संशीतौ अनुमितिः इति शेषः प्रत्यक्षेऽपि अतो नास्ति अनुमानस्य दूषणाद्यैः प्रभावितैः तेन पूर्वोक्त या रीत्या भावानां स्वग्रह स्थितः सामान्याद अनुमानोक्त दूषणं तद्विशेषता। तेन पूर्वोक्त नीत्या ये यत्र वह्नि तत्र धूम इति अनुमान वह्निमान् पर्वतः इति अनुमानेन अपि अनुमानस्य अत्र पर्वते वह्नि धूमात् इति दृष्टान्तेः तत्प्रयोगात् पर्वते इति विशिष्ट शब्द प्रयोगात् दिग्देशाद्यैः आदिना कालो ग्राह्य विशेषिता अनुमितम् इति शेषः। तेन पूर्वोक्तया नीत्या भावानां स्वग्रहः स्थितः सामान्याद अनुमानोक्त दूषणं तद्विशेषतः। ये स्पष्टं न वा? सामान्येन अनुमानोक्त दूषणम् इत्युक्ते इदं पूर्वमेव आगतम् इति शेषः खलु। द्वित्रिवारं सामान्येन स्थूणानुखननन्यायेन एकैव वार्ता बहुवारं प्रकाशितं। द्वितीयाः अत्र केचन श्लोकानाम् आवृत्तिः अपि वर्तते। प्रत्यक्षत्वं प्रसज्येत तथाप्यत्वे तथा आप्तत्वेऽप्यनिश्चयात् स्वातन्त्र्यं न च शब्दस्य रचनात्वेन युज्यते। प्रत्यक्षत्वं प्रसज्येत तथा आप्तत्वेऽपि अनिश्चयात् आप्तत्वे स्वातन्त्र्यं न च शब्दस्य रचनात्वेन युज्यते। शब्द रचनात्वेन स्वातन्त्र्यं न युज्यते। अत्र उदाहरणम् अपि दीयते तद्विशेषतः आप्तविशेषस्य वचनात् भवति पदार्थग्रह इति चेत् प्रत्यक्षत्वं प्रसज्येत। आप्तवचनं तृतीयं प्रमाणं भवति प्रथमं तृतीयं प्रत्यक्षानुमान आप्त शब्द। तो आप्त सामान्य चेत अनुमानोक्तं दूषणम् अत्रापि प्रसज्येत। न सर्वेषाम् आप्तपुरुषाणाम् वचनानां वा एकत्र समवायः शक्यः। तदैवाह सामान्यात् अनुमानोक्त दूषणम् इति अथ तद्विशेषतः आप्तविशेषस्य वचनात् भवति पदार्थग्रहः इति चेत् प्रत्यक्षत्वं प्रसज्येत। अच्छा, तत् प्रत्यक्षम् एव स्यात्, तत् आप्तवचनं न स्यात्। आगम प्रमाणं न स्यात्। तत्तु इत्थं तत्वित्थं यदा शिशुः संबोधयन्ती माता पुरस्थितं काकम् अविलक्ष्य अंगुल्या शिशुवे तं दर्शयन्ती ब्रूते वत्सकाकः। तदा शिशुः अकारोत्तरत्व रूप आनुपूर्वीं काकशब्दस्य श्रवणं प्रत्यक्षं करोति। काकव्यक्तेश्च चाक्षुषं प्रत्यक्षम् इति काकज्ञानस्य प्रत्यक्षत्वं सिद्धम्। अत्र काकज्ञानं प्रत्यक्षं भवति किम्? अत्र दूषणम् अनेन किं दूषणं प्राप्तं? दूषणान्तरं प्राप्तं सिद्धसाध्यदूषणं सामान्यात् अनुमानोक्तदूषणम्। अत्र अनुमानोक्तदूषणम् इत्युक्तम्। और ये काकः मातुः काक इति पदम् उच्चार्य बालकाय अंगुल्याग्रनिर्देशेन काकस्य उपलक्षणे सति तत्र किं दूषणं? प्रत्यक्षत्वं तु भवति काकस्य। तो अयं काकः इति अत्र किम् आप्तवचनं भविष्यति न वा? सतीशा महाभाग तत् वयम् इदानीम् उच्यते श्रावणप्रत्यक्षं चाक्षुषप्रत्यक्षम् उभयम् इत्युच्यते। श्रावणं प्रत्यक्षं चाक्षुषं वा प्रत्यक्षम्?
काक शब्दस्य श्रावण प्रत्यक्षम। अच्छा, श्रुति प्रत्यक्षम इति काक व्यक्तेश्च शब्द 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 प्रत्यक्षम। एवं काक व्यक्तेः चाक्षुष प्रत्यक्षम। अच्छा प्रत्यक्षमेव भविष्यति। हाँ अच्छा, और काक ज्ञान नहीं, प्रत्यक्ष किंतु सामग्री शाब्द सामग्र्याः प्रतिबंधिका। एवं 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 प्रत्यक्ष सामग्री चक्षु शाब्द सामग्री सामग्र्याः शाब्द प्रतिबंधिका। सामग्री प्रतिबंधिका वर्तते। तो प्रतिबंधिका। यदि अङ्गुल्याग्रेण काकः इति निर्दिशन्ति मातुः और बालकस्य माणवकस्य चक्षुरादि संयोगः काकशब्दोच्चारणेन या प्रमा भवति सा तत्र प्रत्यक्षं मन्तव्यं यद्वा आप्तवाक्यं मन्तव्यम्। यद् उपनिषद् तत्र काक इति स्थाने यदि पिता स्यात् किमर्थं श्रावयेत्, किं श्रुतिः मातृवत् अत्यादरात् पितृवत् अत्यादरात्। पिता माता अङ्गे स्थितं बालकं वयं तव तव पिता इति ज्ञापयति, निर्दिशति च। तो तत्र मातुः वचनं प्रत्यक्षं मन्तव्यं यद्वा आप्तवाक्यं मन्तव्यम्। तत्तु अपूर्वे अर्थे सत्तुं शक्यते सम्पदा। यः सिद्धार्थः काको भी प्रत्यक्षतया अवलोक्यते शाब्दी सामग्री अपि अस्ति, अतः प्रत्यक्ष सामग्री शाब्दी सामग्र्याः प्रतिबंधिका। परन्तु यत् अप्राप्यत्वम् अस्ति तदा आप्तवचनमेव प्रमाणम् अस्ति। प्रमाणं किन्तु अस्मिन् काकादि प्रसंगे काकज्ञानस्य प्रत्यक्षत्वम् एव सिद्धम्। प्रत्यक्षत्वमेव सिद्धम्। एवं अनेन अनुमानोक्तदूषणं द्वितीये प्रत्यक्षं दूषणान्तरं माह क्रोधरागादिभिरुपहत आप्तोऽपि कदाचित्वात् आप्तत्वं जह्यात्। तो आप्तत्वे क्रोधरागादिदूषणं तु नास्ति। आप्तत्वे भ्रम विप्रलप्सा करणापाठवादिदूषणेभ्यः आप्तत्वं नश्यति। कथम्? क्रोधरागादि उपहत आप्तोऽपि कदाचित् स्वातन्त्र्यं स्वातत्वम् आप्तत्वं जह्यात्। तो अत्र क्रोधरागादीनां तु अत्र नास्ति प्रसङ्गः। तृतीये दूषणे यदि भ्रम विप्रलिप्सा करणापाठवादिभिः एव आप्तत्वं बाध्यते। आप्तोऽपि कदाचित् यथा क्रुद्धा माता किंचित् किंचित् वस्तु अभिलक्ष्य मातः किमिदम् इति पृच्छन्तं शिशुं ब्रवीति अपेहि तव मुखम्। अत्र ये कीदृशं दूषणं रागा यथा पितुः प्रतिकृतिं समक्षम् अवलोक्य पुत्रं दर्शयन्ती कथयति वत्स तव पिता इत्युभयत्र यस्याः तस्याः अनाप्तत्वम्। तत्र च न पुरुषः आप्तः किन्तु शब्दस्यैव आप्तत्वं तत्र दोषम् आह। स्वातन्त्र्यम् इति स्वातन्त्र्यं शब्दा न स्वतन्त्रा रचनात्वेन कस्यचित् अधीनत्वात् घटादिवत् इत्यनुमानम्। इत्थं शब्दानां बुद्धिमत्कृतरचनावत्वात् स्वातन्त्र्याभावः। तेन च शब्दानां पदार्थबोधकजनकत्वम् इति पदार्थजनकत्वम् इति तात्पर्यम्। पदार्थबोधाजनकत्वम् इति तात्पर्यम्। शब्दानां कर्तृकत्वात् घटादिवत् कस्यचित् रचनात्वेन कस्यचित् अधीनत्वात् अस्मात् हेतोः शब्दानां बुद्धिमत्कृतरचनावत्वात् स्वतन्त्र्याभावः। तेन च शब्दानां पदार्थबोध अजनकत्वम् इति तात्पर्यम्। तत्रापि शब्दद्वारा पदार्थग्रहणेऽपि व्यञ्जकापेक्षा व्यञ्जकस्य पुरुषस्य आवश्यकता। तो एतावता शब्दस्य अपि स्वातन्त्र्यं न च शब्दस्य रजतात्वेन युज्यते। तत्रापि व्यञ्जकापेक्षा
स्यात् परायत्तता एव। परायत्तता नाम पारतन्त्र्यं। परायत्तता पर अधीनता पारतन्त्र्यम् एव। पारतन्त्र्यम्। अर्थापत्यादिना अपि तदनर्होपयोगता भावानां ग्रहणं न संभवति। अर्थात भावानाम् अर्थापत्ति प्रत्यक्षम् अनेन निरसितम् अनुमानं निरसितं तदनन्तरम् इदानीम् अर्थापत्तिं निरसितुं जी। अग्रे वक्ष्यते। ये श्वानः कस्यचित् प्रतिवेशस्य वर्तते। हाँ, बहिर्मार्गे सतीश जी ऊपर वालों का है क्या? ऊपर नहीं है। प्रातिवेश्यः भविष्यति। ये मार्गे भवति। नहि ऋतमनुरौति तत्त्ववादी वराकः नहि किं पंच अद्वैत सिद्धि इत्यस्य अन्ते किं वर्तते? नहि ऋतमनुरौति ग्रामसिंहस्य सिंहः। नहि ऋतमनुरौति ग्रामसिंहस्य सिंहः। बहुधां विलासे प्रातिवेश्याः ग्रामसिंहाः पाल्यन्ते प्रतिवेश्यैः। तत्रापि व्यञ्जकापेक्षा च हेतु जातः। अर्थापत्यादिना नापि तदनर्होपयोगिता प्रतिभा च प्रमाणत्वे वर्ण्यमाना न शोभते। तस्य प्रतिभापि भावानां ग्रहणं न संभवति। तत्र हेतुमः तदनर्होपयोगः तस्या अर्थापत्यादेः अनर्होपयोगता अयोग्यस्थले उपयोगात्। अर्थापत्तिरुपयोगोस्तु तत्र युक्तो यत्रोपपाद्यस्य प्रत्यक्षं ज्ञानम् अस्ति उपपादकस्य च नास्ति। पीवरः देवदत्तः रात्रौ अश्नाति इति। रात्रिभोजनस्य उपपादकं रात्रिभोजनस्य ज्ञानं नास्ति। उपपाद्यस्य देवदत्तस्य पीवरत्वं तु प्रत्यक्षम्। तत्र उपादकस्य कल्पना क्रियते। अत्र तु पदार्थग्रहणे न तादृशी स्थितिः। प्रतिभा नवनवोन्मेषशालिनी प्रज्ञा अपि प्रमाणत्वे पदार्थज्ञानस्य साधनरूपेण वर्ण्यमाना न शोभते। प्रातिभं ज्ञानं पुरा निरसितं मेभ्यः। नहीं, इदानीम् इदं प्रथमतया भवति। प्रमाणत्वेन इदानीमेव। अच्छा। अत्र प्रतिभायाः प्रमाणत्वेन नवनवोन्मेषशालिनी प्रज्ञा अपि प्रमाणत्वे पदार्थज्ञानस्य साधनरूपे वर्ण्यमाना न शोभते। प्रतिभाजन्यं ज्ञानं किं प्रातिभं ज्ञानं न भवति? केचन प्रतिभां प्रमाणत्वेन स्वीकुर्वन्ति। एवं प्रमाणेषु अन्तर्भावयन्ति। के ते? न जाने, मया एवं किन्तु ये तु तद्वत् चेष्टितम् अपि प्रमाणं भवति, ऐतिह्यम् अपि प्रमाणं भवति। ऐतिह्यं प्रतिभा इत्यादि। पदार्थज्ञानस्य साधना च न शोभते। काकतालीयरूपत्वात् काकतालीयन्यायो यथा एकदा कश्चित् काकः उड्यमानो किम् आसीत्? यदा एकस्य तालवृक्षस्य अधस्तात् प्राप्तः काकतालीयन्यायः प्रसिद्धः। तो काकतालीयन्यायेन एव प्रातिभं ज्ञानं भवति किम्? सहसा स्फुरति अस्य पदस्य यो अर्थः इत्याकारकः। अन्यत् किमपि वा? एवमेव अश्वत्तरणन्यायोऽपि यदा अश्वो भूमौ धावति इत्यस्य स्वभावः। कदाचित् भूमौ धावन् अश्वः नदीं प्राप्तः तत्र प्रविष्टश्च नदीमतरत् पारं जगतः। तेन अश्वस्य स्वभावो नदीतरणस्येति न निश्चेतव्यम्।
तथैव कदाचित् केनचित् प्रतिभाज्ञानेन पदार्थो ज्ञातः इति न प्रतिभा सर्वत्र पदार्थज्ञान साधनम् इति पदार्थानां ग्रहणं न केनापि प्रमाणेन संभवति इति सिद्धान्तितं ग्रन्थकर्ता। ग्रन्थकर्ता अत्र सोमानन्दपादः। कथं जी ग्रन्थकर्ता सिद्ध सोमानंद नाथः। ननु पदार्थाः स्वात्मनैव आत्मानं ये प्रातिभं ज्ञानेन काकतालीय न्यायेन कदाचित् प्रतिभा स्यादपि तर्ह्यपि तत्र मुख्यत्वं न भवति अश्वत्तरणन्यायेन। यथा अश्वः अश्वस्य तरणं गौणं धावनम् एव मुख्यं, तद्वत् प्रातिभज्ञानेन प्रतिभया न प्रतिभाज्ञानेन पदार्थज्ञानः स्यात् चेत् तन्न भवति। काकतालीयेनैव प्रतिभज्ञानेन पदार्थज्ञानं भवति। एवमेव काकतालीयन्यायेन कदाचित् एवमेव स्यात्। ननु पदार्थाः प्रतिभा तत्र प्रमाणत्वे वर्ण्यमाना न शोभते। काकतालीय रूपत्वादश्वादेस्तरणादथ तदर्ह जातकस्यापि वासना सा अन्यजन्मजा तज्जातीय धर्मो वा तथा ज्ञान स्वभावता। तदर्ह जातकस्यापि शिशोः वासना अन्यजन्मना वासनया एव जन्म जनता एव चलन्ति धावन्ति इति वत्सा वत्सतरादयः। तथा एवं च तेनैव रूपेण ज्ञानस्वभावता सद्यो जातस्य शिशोस्तनपानादौ प्रवृत्तिः भवति। यतो हि शिवो व्यापकः व्यापकत्वात् शिवत्वस्य सर्वज्ञत्वात् भवेदतः तस्मादेतच्च संज्ञेयं सर्वज्ञस्वात्मा सर्वः आत्मना शिवस्य व्यापकत्वात् सर्वज्ञत्वात् एव एवं भवति यत् जायमानाः सद्यो जाताः वत्सादीनां चलने कूर्दने फूर्दने येषां प्रवृत्तिः दृश्यते। कूर्दन्ति वत्साः, बछड़ा इति पदवाच्याः जाता एव कूर्दन्ति। मनुष्याः तु शिशवः मनुष्याणां सद्योजातशिशुस्तनपानादौ स्वाभाविकी प्रवृत्तिः दृश्यते। यतो हि शिवो व्यापकः सर्वे च प्राणिनः शिवरूपाः तस्मात् तेन हेतुना एवं संभवति इति अस्य आशयः, ग्रन्थकर्तुः आशयः। सच स्वर्गे तस्मात् एतच्च संज्ञेयं सर्वः स्वात्मानमात्मना जानन्नवस्थितो दूरे स्वर्गादौ निरयेऽथवा प्रत्यक्षादि प्रक्रियायास्ततः तथा शिवकृतस्थिते। जानन्नवस्थितो दूरे, जानन् संतिष्ठते। सम्यगवधेयं यत् सर्वं स्वात्मानम् आत्मना जानन् संतिष्ठते। ये आत्मनः सर्वात्मभावम् इति सर्वेषां सहजं भवति इत्याशयः। शिवत्वेन सर्वात्मभाव शिवस्य सर्वव्यापकत्वे सति सर्वज्ञत्वे सति शिवस्य सर्वव्यापकत्वे नैव सद्युजात शिशु प्रभृतीनां स्तनपानादौ प्रवृत्तिः दृश्यते। अत्र जन्मान्तरीय संस्कारः अनेन न स्वीक्रियते। साधारणतया जन्मान्तरी, यतो हि शिशुः पुरापि प्राग्जन्मनि जातः बहुवारं जायमान एव तस्य स्तन्यादौ प्रवृत्तिः दृश्यते। अत एव अस्मिन् जन्मनि अपि तथैव दृश्यते। यथा मशकादौ प्रहाराय यदि कश्चित् पाणिम् उत्थापयेत् तेनैव ते भीताः पलायन्ते मशकादौ। यतो हि ते जन्मान्तरीये प्राक्तने जन्मनि उत्पन्नाः मृताश्च तेन मृत्युभीतिः तेषां हृदये वरीवरति। साधारणतया एवमेव अर्थो विधीयते। किन्तु अत्र शैवशास्त्रकारेण किं प्रोक्तं यत् शिवस्य सर्वव्यापकत्वं सर्वज्ञत्वं च अत्र हेतुः।
कथं नहीं स्वीक्रियते शिशोर्वासना सा अन्यजन्मना अन्यजन्मदा अन्यजन्मजा स्वीक्रियते। साधारणतया, किन्तु अस्य मते शिशुः शिवरूपः, शिवरूपत्वे सति एव यथा शिवः सर्वज्ञ सर्वकर्ता अनेनैव हेतुना जायमान एव स्तनन्धयादीनां स्तन्यपानादौ प्रवृत्तिः दृश्यते। ग्रन्थकर्तुः मतम् एतत्। ग्रन्थकर्तृणा आदौ यत् प्रतिज्ञापितम्, आदौ अस्य प्रतिज्ञा सर्वात्म शिवस्य सर्वात्मत्वम् इति पूर्वं प्रतिज्ञातम्, किन्तु सर्वात्मत्वे सति अपि परिणामित्वं न स्वीक्रियते। किन्तु ग्रन्थकारेणैव इदमुच्यते तदहरजातकस्यापि वासना सा अन्यजन्मजा इति स्वयं कारिकायां वदति ग्रन्थकारः। अच्छा, अन्यजन्मजा भवति। अन्यजन्मजा कथं भवति इति अत्र अस्य सर्वज्ञत्वं हेतुः। यदि अन्यजन्मजा वासना तस्यापि कश्चित् हेतुः अपेक्षते, तो सातत्य शिवस्य सर्वेषु शिशुवादिषु सर्वात्मभावेन प्रविष्टे सति अपि शिवस्य सर्वज्ञत्वे सति शिवस्य सर्वकर्तृत्वे सति तस्य सातत्यं भवति। नो चेत् सा वासना मृत्युसमकालिका कथं न नश्यति। काले एवमेव अनेन अत्र किञ्चित् अस्मिन् वैशिष्ट्यम् एव तावत् उपन्यस्तम्। आत्मनः प्रत्यक्षे एषैव प्रक्रिया प्रौढादीनां कृते बालानां च कृते शिवकृतस्थितिः परमशिवेन एतादृशी व्यवस्था कृता यथा बालोऽपि स्तनपानादौ इष्टसाधनवत्या प्रवर्तते। तत्र परमेश्वरस्यैव कयाचित् अचिन्त्यशक्तिना स्वयं शिवेन एवं व्यवस्थापितः सन् बालकः स्तनपानादौ प्रवृत्तः भवति इत्यनेन सर्वेपि इमे सर्वे व्याख्याता नौतरभ्रान्तिनाशादौ सम्यक् दृष्टिसमुद्गमाद् यमसैनिक दृष्टिधरादेः चलनोद्गमात् भूकम्पनाच्च शेषादिश्चलनाच्चैव सर्वतः गमागमेन वायुवादे कान्या भवति चेतना। सर्वत्र देवतात्मत्वात् जडेषु अपि उपवर्णिता भूतादेशोदुपायेन दृष्टे दीपादुपायता उपायता। ये नौकायाम् आरूढ़ः यथा नद्यां स्वयं स्थिरः और तटादीनां च चलनं अवलोकयति, तस्य भ्रान्तिः नाशादौ सम्यक् दृश्यसमुद्गमात्। तेन यदानीं सा नौकायाभ्यन्तरे दृष्टिं प्रसारयति, संवृत्य बहिरात् दृष्टिं संवृत्य अभ्यन्तरे, तदानीं सभ्रमः नश्यति। नौतौरूढे अहमेव नावारूढो नावासः चलन्नासन् नेमे वृक्षादयः इति सम्यक् दृष्टिः यथार्थज्ञानस्य समुदयात् कान्या भवति चेतना इत्यनेन अन्वयः। हे त्वन्तराण्य कान्या भवति चेतना, समुदयात् अन्या कापि चेतना न भवति। हेत्वन्तराण्याः यमसैनिकेति। अत्र हेतुः वर्तते, उदाहरणं वा? उदाहरणं मन्यते हेतुः। हेत्वन्तराण्याः यमसैनिकेति, यमसैनिकानां यमदूतानां सा या सद्दृष्टिः काले सति वर्तमाना घोरा भयावहा दृष्टिः तथा भीतचित्तस्य मूर्षोः धरादेः गृहादेः चलनोद्गमात् सर्वे भ्रमीकुर्वन्ति इत्यर्थज्ञानोत्पत्तेः। एतद्द्वयं व्यक्तिगतं यथार्थ अयथार्थज्ञानम् आध्यात्मिकम् अथादिभौतिकम् आह।
तो अयथार्थज्ञानस्य उदाहरणानि एतानि। जी किं भवता किं कासः जातः, छिक्का भवति? नहीं किमपि निर्मीयते अच्छा अच्छा, ज्वरः तु नास्ति? तस्य गन्धः अच्छा, ज्वरः तु नास्ति? नहीं टीचर अच्छा अच्छा, किञ्चित् तत्र निर्माणं महानसे क्रियते महानसे महानसे एवम् एवम्। तत्र मरीचिका। अच्छा, गमागमेन वायुवादि कान्या भवति चेतना, कान्या भवति चेत् न कान्या इति का अर्थः, अन्या भवति अर्थात् अन्या कापि चेतना न भवति इत्येव अर्थः। का अन्या सर्वत्र का अन्या भवति चेत् चेतना भूकंपनाच्च शैषादि शेषादिचलनाच्चैव। शेषः, अच्छा ये नागः, शेषनागः, तस्य चलनेन भूः आदिना दिक्कुञ्जरादयो ग्राह्या तत् सर्वस्य चलनात् स्वस्थानादपगमात् भुवः कम्पनं भवति। तस्मात् इदानीम् अधिभौतिकं मा सर्वतः गमागमनेन इति सर्वतः सर्वत्र पृथ्वी अंतरिक्ष स्वरलोकादौ वायुआदिना कर्मेन्द्रिय ज्ञानेन्द्रिय मनोबुद्धीनां परिग्रहः। ज्ञानेन्द्रिय तस्य गमागमेन आवागमेन हेतुना कान्या चेतना भवति शिवमपाय। शिव व्यतिरिक्तस्य शिवे सर्वात्मभावेन वर्तमाने सति एव एवं विधा चेतना भवति। जी जी यत्र यत्र मनो याति ज्ञेयं तत्रैव चिन्तयेत् चलित्वा यास्यते कुत्र सर्वं शिवमयं यतः। शिवमयं यतः विषयेषु सर्वेषु तत्र तत्र समाधयः इति अस्माकम् उपनिषत्सु। जी यत्र यत्र मनो याति तत्र तत्र समाधयः। विषमेषु च सर्वेषु इन्द्रियार्थेषु च स्थितं यत्र यत्र निरूप्येत नाशिवं विद्यते क्वचित्। शिवसूत्र विवरणे शिवसूत्र सर्वेषु स्थानेषु व्यक्तिषु वा देवतात्मत्वात् शिवात्मत्वात् जडेषु पृथिव्यादिषु अपि उपवर्णिता चेतना इति शेषः। तथा चोक्तम्। तस्मात् शब्दार्थचिन्तासु न सावस्था न या शिवः भोक्तैव भोग्यभावेन सदा सर्वत्र संस्थितः। तस्मात् शब्दार्थचिन्तासु, ये अत्र शब्दार्थचिन्ता अपि एवं विधा अपि अन्वयः समीचीनं वर्तते। शब्दसु अर्थसु चिन्तासु कापि अवस्था ईदृशी नास्ति या शिवात्मिका न स्यात्। तत्र चेत् सुप्रसिद्धत्वे तत्र चेत् सुप्रसिद्धत्वे तथा तत्र प्रसिद्धितः तुल्यकालं द्वैधं अलक्ष्यता। इदानीं प्रत्यक्षे जगति वर्तमाने कार्यकारणाभावे शिवतत्त्वमेव सुप्रसिद्धत्वे सति तत्र प्रसिद्धिताः एवं प्रसिद्धिना हेतुना तुल्यकायं द्वयोर्द्वैधं नैव तदलक्ष्यता। ये दौष्ठुल्यं, किं दौष्ठुल्यं पुरा एकवारम् आगतं। जी दौष्ठुल्यं, दौष्ठुल्यम् इत्यस्य व्युत्पत्तिः कथं भवति? सवै महाभागाः सन्ति गता वा? जी सन्ति सन्ति। दौष्ठुल्यम् इति पदस्य को अर्थः? दौष्कुल्यं ठकारः, ठक् उत्तरवर्ती ठक्। दौष्ठुल्यं टकारो उत्तरवर्ती ठकारः। दौष्ठुल्यं दुष्ट इति इत्यस्य दुष्ठुलः माने अत्यन्तं स्थूलम् इत्यर्थः। एवं स्थूलता, दूषितं स्थूलं तस्य दौष्ठुल्यम् इत्यर्थः। माने स्थूल भावः इत्यर्थः।
ओ अच्छा, अत्र दौष्ठुल्यम् अस्ति। अत्र इदानीं प्रत्यक्षे जगति वर्तमाने कारणभावेऽपि शिवत्वम् एव इति धिया प्राह पोतादेश्च। यथा दृष्टे प्रत्यक्षे व्यावहारिके जगति पोतादौ उपायेन साधनेन आगमन सूचकेन इत्यर्थः। दीपादेः अत्यूर्ध्वं लम्बमानस्य प्रकाशस्य उपायता पोताद्यागमन सूचता। तत्र जी दृष्टे जगति सुप्रसिद्धत्वे ये किं लाइट हाउस इति नाम राइट हाउस जी जी लाइट हाउस भवति सुप्रसिद्धत्वे प्रसिद्धाः अस्ति। तथा तेनैव प्रकारेण तत्र प्रत्यक्षत्वे अप्रत्यक्षे सूक्ष्मेऽपि जगति प्रसिद्धितः ज्ञानकारणरूपेण वर्तमानस्य कस्यचिदपि हेतोः प्रसिद्धत्वात् कः स हेतुर्भवितुमर्हति हृदे शिवत्वात्। शिवतत्वात् शिवस्य सर्वात्मभावमन्तरेण अनेन सर्वे अत्र निरसिताः सन्ति सोमानन्दवादेन। द्वयोः दृष्टादृष्टपदार्थयोः तुल्यकालम् एकस्मिन्नेव काले द्वैधं द्वित्वं भिन्नत्वम् इत्यर्थः। अतः एवं न हि यो पदार्थो न दृष्टो नाप्यदृष्टः तदलक्ष्यता सपदार्थो वलक्ष्यो बुद्धिर्विषयो नास्ति इति भावः। ननु बहुतु नाम दृश्यादृश्यपदार्थानां तुल्यकालत्वं तद्देशत्वं तुल्यदेशत्वं तेषां कथं स्यात्। अस्मिन् मम पुस्तके बह्व्यः अशुद्धयः सन्ति, मुद्रणा अशुद्धयः। तत् कथं स्यात् इति चेत् न तत् तुल्यदेश्यत्वं तथा यथा स्यात् तथा अग्रे आत्मेच्छातः स्थिता भावाः स्वशक्त्या घनरूपत्वे एवं सर्वेषु भावेषु इत्यादि श्लोकैः वक्ष्यते इति शेषः। तत् तत् तुल्यदेशत्वं तेषां कथं स्यात् इति तत् इतः परं दशभिः श्लोकभिः विविच्यते। सूक्ष्मत्वात् तर्हि अदृश्यत्वम् अस्पृश्यत्वम् अमूर्तया तैरदृश्यैर् यदारब्धं तत्तथैवाथ संहतैः। अणूनां मूर्तत्वादेवं चेत् किं न दर्शनं। ज्ञेया अवयवैनैतैः यावददर्शनाः। अत्र सूक्ष्मतराणां भावानाम् अत्र विवेचनं क्रियते। तद्देशत्वं पदार्थानाम् अमूर्तत्वं सिद्धान्तयितुं तेषां मूर्तत्वम् उत्थापयति पूर्वपक्षरूपेण सर्व एवेति भावाः पदार्थाः सूक्ष्मतरादिना स्वरूपेण मूर्ताः आकृतिमन्ताः। एते च सूक्ष्मतरादिना अणुकत्रसेरणद्व्यणुकरूपेण अवयवेन यावत्कालं यावत् परिमाणं च अदर्शनः दर्शनायोग्याः न भवन्ति तावत्कालं तावत् परिमाणं च ज्ञेयाः। एवं चेत् तदा यदा भावाः मूर्ताः तदा अणूनां परमाणूनां द्व्यणुकानां च मूर्तत्वात् दर्शनं प्रत्यक्षं किं केन कारणेन नास्ति इति प्रश्नः। तथा हि महत्त्वे सति उद्भूतरूपत्वम् अतिदूरात् अतिसामीप्यात् सांख्यकारिकायां वर्तते अनुपलब्धि हेतु। संघाते यदि संघाते स्थिताः परमाणुनिदानं घटाद्याकरेण यदानीं संघाते स्थिताः तदानीमेव प्रत्यक्षा भवन्ति अन्यथा नहि इति चेत् अग्रे पठ्यताम्। अच्छा, भवतां कश्चित् कासः वर्तते, चिका वर्तते। रामसराई महाभागाः पठिष्यन्ति। कुत्र आगतः विचारणा? खडशीतितमः श्लोकः। दृश्यत्वं तेषु संघातात् किं तेषां रूपताक्षतिः स्वरूपमिश्री भावो वा नैवं चेत् तर्हि अमूर्तता। ये सूक्ष्मतरा भावा मूर्ता अमूर्ता भावा कथं भवन्ति इत्यस्य विवेचनं क्रियते। स्वरूपं मिश्री भावो वा नैवं चेत् तर्हि अमूर्तता। ये तत्र पृष्ठतो वृत्ता
पृष्ठतो पृष्ठतो ते प्रत्येकम् अमूर्तकाः अमूर्तकाः अमूर्तत्वेन भावानां दर्शनं नान्यथा भवेत्। ये स्पष्टम् अति अणूनां मूर्तत्वं कथं भवति, अमूर्तत्वे सति दर्शनं भवति, संघाते सति दर्शनं प्रत्यक्षं भवति, संघाते असति दृश्यत्वं न भवति इत्यादि अनेन प्रोक्तं। ज्ञानस्वरूप गृहाणां तद्ग्रहः किल अतत्स्वरूपरूपत्वे नान्यस्य गृहात् ग्रह एवं इंद्रिय शक्तीनां ज्ञानमन्तः प्रवेशनात् सामान्यामूर्तता व्याप्त्वा यमूर्तत्वं तदग्रतः। ग्रह पदार्थाः ये पाणिनीय सूत्रे ग्रह व्रीद्रि निश्चिगमश्च ये तृतीय अध्याये कश्चित् सूत्रम् उदाहृतं। गृह्यन्त इति ग्रह मृदु निश्चिगमश्च मृदु वृद्रि वृद्रि ग्रह वृद्रि निश्चिगमश्च इति अकारान्तः अच् प्रत्ययान्तः ग्रह्णाति ग्रह अच् प्रत्ययान्तः इति अच् प्रत्ययान्तः अनेन जलचरे तु ग्राहः जलचरे ग्राहः अन्यत् तु ग्रहः इत्यर्थः। ग्रह ज्ञानमेव स्वरूपं येषां ते ग्रहाः तेषां ज्ञानस्वरूप पदार्थानां तद्ग्रहात् ज्ञानग्रहात् अनुव्यवसायात् इत्यर्थः। अनुव्यवसायः इंद्रियव्यापार इंद्रियभ्य अर्थ ग्रहणम् इत्येव अत्र ये नैयायिकानाम् अनुव्यवसायः विपरीतं वैयाकरणानाम् अनुव्यवसायः। ज्ञानग्रह इति आगतम् अतः अनुव्यवसाय इत्येव ज्ञानग्राहकं ज्ञानग्रहात् अनुव्यवसायात् तद्ग्रह पदार्थः ज्ञानम्। यतो हि पदार्थानां ज्ञानस्वरूपा अतो ज्ञानस्य ज्ञानेन अनुव्यवसाय परपर्यायेण इव पदार्थानां ज्ञानं जायते। ज्ञानेन अनुव्यवसाय अपरपर्यायेण ज्ञानेन तो येषां मते ज्ञानमेव अनुव्यवसायः भवति किम्? नहीं, अनुव्यवसायेनैव पदार्थानां ज्ञानं भवति इति उच्यते। केवलं यावत् पर्यायः लिखति अत्र ज्ञानं कारिकायां ज्ञानस्वरूपग्रहाणाम् इत्यत्र ज्ञानस्वरूपशब्दार्थः उक्तः अनुव्यवसाय रूपेण। अनेन टीकाकर्तृणा ज्ञानम् एव अनुव्यवसाय अपरपर्यायः इति लिखितं। ज्ञानमेव अनुव्यवसायः नैव। ज्ञानम् अनुव्यवसायपर्यायः न भवति वा? केषाञ्चित् मते भवति, केषाञ्चित् मते न भवति। अनुव्यवसायः अन्यथा परिभाष्यते। न्यायिकानां परिभाषा पृथक् वर्तते, तेषां पृथक् वर्तते। तदपि ज्ञानं भवति, किन्तु ज्ञानशब्दस्य पर्यायस्तु न भवति। ज्ञानस्य अनुव्यवसायः भवतां पार्श्वे कश्चित् ग्रन्थः आसीत् ग्लोसरी वेदान्त इत्यस्य। पश्चात् अवलोक्य इदानीं चिह्नितं चिह्नं भूत्वा अग्रे सर्यते। किञ्चित् सम्पूर्ण काचन एव कारिका अवशिष्टा। अद्य पूरयिष्यामः, श्वः सम्पूर्णतां भविष्यति। काचित् त्वरा तु नास्ति। ज्ञानेन अनुव्यवसाय अपरपर्यायेण इव पदार्थानां ज्ञानं जायते। अत्र अनुव्यवसायः यत्रेभ्यः लिखितं तत् मयि नैयायिकरीत्या भविष्यति। नैयायिकेभ्यः अनुव्यवसायः किञ्चित् भिन्नतया परिभाष्यते। यावत्कालमहं घटज्ञानवान् अस्मि तावत्कालं घटज्ञानस्य नैरर्थक्यम् इत्यभिप्रायः। तथा चोक्तम् ईश्वर प्रत्यभिज्ञायां प्राणिवार्थो प्रागिव
प्रागिवार्थो प्रकाश स्यात् प्रकाशात्मकतया विना। प्रागिवार्थो प्रकाश स्यात् प्रकाशात्मकतया विना। यदि प्रकाशात्मना शिवेन न अधिष्ठितं तत् प्रागिव यथा अर्थः पुरा अप्रकाशः भवति स्पष्टं नास्ति। यावत् कालम् अहं घटज्ञानवान् अस्मि तावत् कालं घटज्ञानस्य नैरर्थक्यम् इत्यभिप्रायः। काचित् मुद्रणा शुद्धिः तु नास्ति। यावत् कालं हिन्द्यामपि वर्तते। यावत् कालम् अहं घटज्ञानवान् नास्मि तावत् कालं घटज्ञानस्य नैरर्थक्यम् इत्यभिप्रायः। विसङ्गतं प्रतीयते। नहीं सम्यक् अस्ति शिष्यः। किञ्चित् विविच्यताम्। यावत् कालं घटज्ञानवान् अस्मि एवम् अयं घटः इति ज्ञानानन्तरं घटमहं जानामि इति यावत् अनुव्यवसायो न जायेत तावता घटप्रकाशो न भवति। अत एव तत्स्थाने अस्माभिः जगदान्त्यप्रसङ्गः इत्युच्यते खलु। तज्ज्ञानं कथं प्रकाशेत पुनः अनुव्यवसायान्तरम् इति मत्वा अन्ततो गत्वा अस्माभिः साक्षी इति चिन्त्यते खलु। अस्मिन्नेव प्रकरणे ज्ञानभासकम् एकम् अपेक्षितम्। ज्ञानग्रहात् अनुव्यवसायात् अन्यस्य पदार्थस्य घटपटादेः ग्रह ज्ञानम् अयं घट इत्याकारकः नैव स्यात् इत्यर्थः। यतो हि ज्ञानम् अमूर्तं पदार्थाश्च ज्ञानस्वरूपाः तस्मात् तेषाम् अमूर्तत्वे नास्ति संदेहः लेशावसरः। एवमेव अंतःप्रवेशनात् अनुव्यवसायात् इन्द्रियशक्तीनां ज्ञानकर्मेन्द्रियेषु वर्तमान रसन श्रवण विहरणादि शक्तीनां ज्ञानं तेषां ज्ञान रसयामि चाक्षुषयामि शब्दयामि चाक्षुषयामि शोभनं साधुप्रयोगः न जायते। हाँ, नाम धातु। अच्छा नाम धातु अच्छा चाक्षुषयामि चक्षुर्व्यापारेण योजयामि चक्षुर्व्यापारेण योजयामि चाक्षुषयामि शब्दयामि एवमेव शब्दयामि इत्याकारकं जायत इति शेषः। कथमाकार घटना व्योमनि नित्ये व्योमनि नित्येव नीलता आत्मेच्छातस्थिता भावः स्थितैव असौ अमूर्तता मायीयत्वे जगति वा प्राकृते वा अन्यथापि वा अमूर्तकारणैर्योगात् तन्मूर्तत्वं निवार्यते। अविद्यायोगतो वापि शाक्तरूपत्वतोऽपि वा ज्ञानस्यापि बहिरूपे शब्दरूपेऽपि वा तथा। बहिरूपे ज्ञानस्य बहिर्भावात् एतावता तु स्पष्टम्। एतदेव हि युक्तं तु घटादेर् बाह्यमेकता कुड्यादि निर्गताच्चैव योगिनां क्वापि दर्शनात्। योगिनः सूक्ष्मकायं निर्माय भित्त्यादीनां परं गच्छन्ति। एतदेव हि उक्तं तु घटादेर्बाह्यम् एकतः कुड्यादि निर्गतात् चैव योगिनां क्वापि दर्शनात् अग्रक व्यवधानादेः अथ चेत् कार्यनाशितः पदार्थवित् प्रक्रियैव सः। न यस्य कश्चित् भिन्नः अर्थः भवति। कुड्यादि निर्गतात् चैव घटा जगति विश्वे मायेयत्वं मायया विकारत्वे
प्राकृते प्रकृता संभूते अन्यथा परमाणुवादि जनिते एतत्त्रयं क्रमशः वेदांत सांख्य वैशेषिकाणां मतम्। अच्छा। तथा अमूर्त कारणे मायादि योगात् तन्मूर्तत्वं पदार्थानां मूर्तत्वं निवार्यते न स्वीक्रियते। तद्यपि क्रियावत्वं मूर्तत्वम् इति सिद्धान्तेन परमाणुषु क्रियासत्वात् तेषां मूर्तत्वं वर्तते। तथापि सर्वसाधारण प्रत्यक्ष विषयत्वाभावात् अत्र तेषाम् अमूर्तत्वम् जी। उक्तम्। हाँ, उत्तम। विश्वस्य उत्पत्ति विषये मतान्तराण्याः अविद्यायोगात् इति बौद्धमतानुसारेण इत्यत् बौद्धा हि अविद्यया जगत् उत्पत्तिं मन्यन्ते। जी। बौद्धैः अविद्या प्रतीत्य संस्कारः, संस्कार प्रतीत्यः विज्ञानं, विज्ञान प्रतीतिः नामरूपे, नामरूप प्रतीतिः एवं येषां कश्चित् प्रतीत्य समुत्पादः वर्तते। जी। प्रथमा अविद्या शाक्तरूपत्वतोऽपि वा इत्यत्र शाक्तमतसंकेतः। ज्ञानस्यापि बहिरूपे इति विज्ञानवादी बौद्धाः। ठीक, सम्यक्। शब्दरूपे वा इति वैयाकरणानां शब्दविवर्तवादः, शब्दार्थविवर्तवादः, शब्दविवर्तवादः। जी। अनादिनिधनं ब्रह्म, जी। ब्रह्मतत्त्वं यदक्षरं विवर्तते अर्हभावे प्रक्रिया प्रक्रिया यत्किमपि मतमनुसृत्य विश्वस्य उत्पत्तिं मनुतां भवान् एतदेव हि युक्तं यत् घटादीनाम् अस्तित्वं प्रत्यक्षीक्रियते बाह्यं तत् एकदा एकस्मादेव शिवतत्त्वात्। तो येषां मते यं कमपि मतम् अवलम्ब्य घटादीनां प्रत्यक्षत्वं यदि स्यात् तत् तर्ह्येव भवति यदि एक तत् एकः शिव एव एकः शिव एव सर्वात्मभावेन घटाद्याकारेण स्थितः। जी। ननु परमशिवो अमूर्तः कथं तस्मात् अमूर्ताद् इदं मूर्तं जगदाविर्भवति चेत् तत्र कार्यस्य नाशे तत्कार्ये तत्कार्यनाशितः क्षणलक्षाणि जायन्ते क्रमात् तद्विनाशतः। तथा उत्पत्तौ क्षणानन्त्यम् ईश्वरेच्छावशात् क्षण एको न चैवं तत् चेश्वरेच्छा विरोधकृत्। घटकार्यस्य नाशे सति घटकार्यस्य कार्यं घटरूप विषयस्य घटनाशस्य स्वरूपकार्यस्य प्रयोज्यनाशिता भवति। अर्थात घटनाशेन उत्पन्न नाशिता घटनाशेन उत्पन्न नाशिता कार्यस्य नाशे कार्यकार्ये तत्कार्ये नाशिता भवति। क्षणलक्षणानि जायन्ते क्रमात् तद्विनाशतः। तथोत्पत्तो क्षणानन्त्य ईश्वरेच्छावशात् अथ उत्पत्ति क्षणानन्त्य। जी। पाठ एवमेव अनन्त्य। तथा उत्पत्तौ क्षणानन्त्यम् ईश्वरेच्छावशात् अथ क्षण एको न चैवं तत् चेत् ईश्वर इच्छा विरोधकृत्। एकः अपि क्षणः ईश्वर इच्छा विरोधकृत् क्षणः न भवति। एवं आश्रयीनाशेषु क्रमात् तत्तद् अविनाशतः घटनाशे कपालद्वयं तन्नाशे कपालिका चतुष्टयम् इत्येवं रूपेण क्रमशो द्व्यणुकविनाशे परमाणु शेषता यावत् क्षणलक्षणानि अनन्तलक्षणानि जायन्ते। घटनाशः इत्यत्र घटमुद्गरनिपातयोर्घटनाशादिवत् तत्र घटनाशः मन्यते। कपालिका चतुष्टयम् इत्येवं रूपेण क्रमशो द्व्यणुकविनाशे परमाणुशेषतां यावत् क्षणलक्षणानि अन्तलक्षणानि जायन्ते व्यतीयन्ते इति कथं पदार्थानां क्षणिकत्वम् इत्याक्षिप्तो बौद्धराधान्तः। पुनराक्षिपति तथा उत्पत्ताौ इति यथा पदार्थनाशे
तथा पदार्थानाम् उत्पत्तावपि क्षणानन्त्यम् क्षणानन्त्यम् इति अहो विचारचारुत्पातुर्यं बौद्धानां बौद्धविदुषः। पुनराक्षिप्तो बौद्धराधान्तः पुनराक्षिपति तथोत्पत्तौ इति तथा पदार्थनाशे तथा पदार्थानाम् उत्पत्तौ अपि क्षणानति क्षण एको न चैवं तत् चेश्वरेच्छा विरोधकृत् एकक्षणत्वं लक्ष्यस्य बहुकालस्य नारहता क्षणभङ्गात् न चैवं हि सनिवार्य अत्र अष्टक्षणावस्थायाम् अत्र अष्टक्षणानां कश्चित् एकक्षणं लक्ष्यस्य तस्यैव शास्त्रार्थः वर्तते तत्सदृशम् एव शास्त्रार्थः न हि विचारचातुर्यं बौद्धविदुषां न च ईश्वर इच्छावशाद् एक एव क्षणः कार्योत्पत्तिविनाशयोरस्ति इति वाच्यम् तन्मतस्य ईश्वरेच्छाविरोधकारित्वेन अयुक्तत्वात् लक्ष्यस्य पदार्थस्य एकक्षणत्वम् एकक्षणवर्धमानत्वं बहुकालस्य पदार्थस्य अनेकक्षणस्थितेः अर्हता नास्ति क्षणभङ्गात् इति क्षणभङ्गः पदार्थानां द्वितीयक्षणविनाशित्वात् यदि यद् भवतां मतं न चैवं सः क्षणभङ्गवादः ननु तर्हि क्षणपरिणामिनो भावाः भावादृते चित्शक्तेः इति योगसूत्रभाष्योक्तेः किं स्वारस्यम् इति प्रश्ने परिणामो नाम नैव विनाशः किन्तु रूपान्तरता सोऽपि न द्वितीयक्षणवृत्तिः अपि तु तृतीयक्षणो जायमानः सेयं प्रवाहनित्यधारावाहिकता प्रकृतिविकृतीनाम् अन्यथा कूटस्थनित्यत्वे तु प्रकृतिविकृतेः संसारे एव न स्यात् इति अलमन्यथा विचारितेन प्रकृतम् अनुसरामः बौद्धमतं निरसितं बौद्धमतेपि बौद्धानां बौद्धानामेव किमस्ति उपपत्तिं परिकल्प्य तस्य निरासः कृतः तेन सर्वेषां चराचराणां स्थूलसूक्ष्माणां समता स्फुटा सर्वेषां शिवरूपत्वात् स्वशक्त्या घनरूपत्वे शिव आस्ते क्वचित् तथा स्थितं सर्वम् अमूर्तत्वे सर्वेषां समता स्फुटा सर्वज्ञत्वादशेषस्य तदर्हज्जातदारके क्षीरादिके निगलनात् तदा काले अशिक्षिते उदरस्थस्य च ग्रासग्रहणात् मातुरन्तरे अशिक्षितानां तरणात् प्राणिनां निम्नगाज्जलात् सर्वज्ञत्वे किं न सर्वे सर्वज्ञासु शरीरिणः सर्व एव हि सर्वज्ञाः मनः संकल्पनावशात् येषां मते अनादिबोधिता वर्तते रुद्रस्य विष्णुः अनादिबोधितः सर्वे जनाः अनादिमत् सर्वज्ञा एव भवन्ति जगतः एभ्यः यदि तत्तत् संसर्गोपाधि व्यावर्धनेनैव सर्वज्ञः शिवः यथा अस्माकं मते सर्वज्ञत्वं नाम सर्वता सर्वनाम ज्ञप्तिमात्रं त्वं च सर्वज्ञत्वम् इति मन्यते तत्र किं बहु तस्मिन् तु अत्यधिकं सामञ्जस्यम् अपि उपलभ्यते येषां मतमपि तया रीत्या सुष्ठुतया साध्यते किन्तु एभ्यः क्षीरादेः सर्वज्ञत्वे हेतु क्षीरादिनिगलनम् अशिक्षितानामपि बालकानां क्षीरादिनिगलनम् उदरस्थस्य ग्रासग्रहणं मातुरन्तरे अशिक्षितानां तरणात् मन्ये सर्वज्ञत्वं नाम पशुपक्षिषु निसर्गतः भवति मनुष्येभ्यः अध्ययनाध्यापनेनैव समायाति एवमेव शिवात्
शिवरूपत्वात्। शिवस्य सर्वात्मभावेन व्यापकत्वात्। सर्वज्ञत्वेन किं सर्वे सर्वज्ञासु शरीरिणः सर्वे एव हि सर्वज्ञा मनः संकल्पनावशात्। तर्हि सर्वे किं सर्वे सर्वज्ञा कथं न भवन्ति? तेषां मते सर्वे सर्वज्ञाः मनः संकल्पनावशात् सर्व एव सर्वज्ञाः नास्त्यत्र सन्देहलेश इति इत्यनेन सूचितम्। भवतां निदेशक महाभारत विशुद्ध शुद्धानंद पाठक वर्याः कथयन्ति स्म सर्वः सर्वो न जानाति। तेषां ते भृशम् उल्लिखति स्म सर्वः सर्वो न जानाति, किन्तु येषां मते अस्त्येव तावत् सर्वेषां सर्वज्ञत्वम्। संकल्पस्य महत्त्वं बोधिष्यति संकल्पकेन इति। संकल्पो अस्यास्ति इति संकल्पः शेषाद् विभाषा तेन कप् प्रत्ययन्तं संकल्पः तेन संकल्पवता दृढ़निश्चयवता इत्यर्थः। ये त्रिपुर सिद्धान्ते भी वर्तते। निश्चयदार्ढ्यात् सिद्धयः भवन्ति। सत्यसंकल्पत्वादि सिद्धयः निश्चयदार्ढ्यात् भवन्ति इति त्रिपुर सिद्धान्ते वर्तते। चित्तेन मनसा तत्तद् ज्ञानं भिन्न भिन्न विषयाणां ज्ञानम् असंशयं भवति इति शेषः। तथा पातञ्जलियोगसूत्रं प्रातिभाद्वा सर्वं। प्रातिभं नाम तारकं ज्ञानं येन वा सर्वं जानाति योगी इति तदभाष्यम्। पातञ्जलानां सर्वज्ञत्वम् अपि तादृशं न भवति। तेषाम् ईश्वरे तत्र निरतिशय सर्वज्ञत्वबीजम्। ईश्वरे अन्यथा सर्वज्ञत्वं नाम तर्कव्याकरणादीनां सर्वेषां विषयाणां ज्ञानं भवति इत्येव स्थितिः स्यात्। तादृशं सर्वज्ञत्वं किं भवति सर्वेषां प्राणिनां? नैता। भगवता भाष्यकारेण यदुक्तं सर्वं नाम सर्वं सर्वरूपत्वम् और ज्ञप्तिमात्रत्वम् एव सर्वज्ञत्वम्। माण्डुक्यकारिकायां वर्तते तेनैव स सर्वज्ञो महामुनिः। ओंकारः विदितो येन स सर्वज्ञः महामुनिः। अत्र सर्वज्ञत्वं परिभाषयन् सर्वत्वं सर्वात्मत्वं नहीं सर्वरूपत्वं और ज्ञप्तिमात्रत्वं च सर्वज्ञत्वं भवति। सर्वभावग्रहणात् अग्रे पठ्यताम्। सर्व एव हि सर्वज्ञा मनस्संकल्पनावशात् संकल्पकेन चित्तेन तत्त्वज्ञानमसंशयं संकल्पानां सत्यत्वं पुरस्तात् प्रतिपादितं। सर्वभावग्रहणता योग्यत्वाद्वा क्रमस्थितेः प्रत्यक्षाद्यैरुपायैर्वा निरुपायतयापि वा तत्तद्रूढिवशाद्वापि सर्वज्ञत्वप्रवर्तनात् सर्वे सर्वात्मभावेन सर्वज्ञाः व्यवस्थिताः। सर्वे भावाः अनेनापि अस्माकं मतम् एव तावत् प्रकारान्तरेण साधितम्। सर्वे भावाः स्वमात्मानं जानन्तः सर्वतः स्थिताः। क्षणतत्क्रमयोः संयमाद् विवेकज्ञानम्। जी अभी तो अहम गढ़ जाने उक्त क्रमेण सर्वज्ञस्य असंभवारिकामपि निरस्य इदानीं निरसनफलमाह सर्वे पदार्थाः सर्वज्ञत्वस्य असंभवान् आगणिकामपि निरस्य इदानीं निरसनफलमाह पदार्थाः सर्वज्ञाः सन्ता सर्वात्मभावेन व्यवस्थिताः। सर्वज्ञानां सर्वात्मभावेन न केवलं स्थितिरेव अपितु ते घटादयः आत्मानम् अपि जानन्तः तिष्ठन्ति। तदैव आह सर्वे भावा इति मदात्मना इति सर्वात्मभावेन अवस्थिते स्वरूपं विशदयति। अहं घटं जानामि इत्यादि व्यवहारिके ज्ञाने परमार्थतो द्वयी स्थिता घटो मदात्मना वेद्मि वा अस्ति अहं च घटात्मना वेद्मि।
अत्र ज्ञानविषयत्वं ज्ञानाधिकरणगतं चोभयेति लक्षितं ग्रंथकर्त्रा। अतः परं सर्वस्य शिवात्मकत्वात् शिव एव ज्ञानकर्ता न तु कश्चित् अन्यः इति निर्दिश्यते। ये अनेन हिन्द्यां लिखितं यत् सर्वेषां पदार्थानां ज्ञानस्य योग्यताः प्राप्त्यर्थे तस्य क्षणतत्क्रमयोश्च तत् संयमात् क्षणतत्क्रमयोः संयमात् विवेकजं ज्ञानम्। तो तत्सर्वं गुरुपरम्परया ईदृशं सर्वज्ञत्वं भवति। सदाशिवात्मना वेद्मि सवा वेद्मि मदात्मना। शिवात्मना यज्ञदत्तो यज्ञदत्तात्मना शिवः। अच्छा, अन्योन्य यथा त्वं तदेव तदेव तत् इति किम् अस्य युक्ते किं विधानं भवति? मात्रा पादा मात्रा मात्रा पादाः। तत्र माण्डूक्ये अस्य काचित् रीतिः वर्तते। अस्य एवं विधस्य प्रतिपादनस्य काचित् रीतिः वर्तते। सदाशिवात्मना वेति सवा वेति मदात्मना शिवात्मना यज्ञदत्तो यज्ञदत्तात्मना शिवः। प्रायशः जनाः चिदात्मकेषु एव शिवत्वम् इति विषये भ्रान्ताः सन्ति। जडेषु अपि शिवत्वम् इति इमे आगमिकाः स्वीकुर्वन्ति। सर्वस्य सर्वमस्तिः नानाभावात्मकरूपकैः मदरूपत्वं घटस्यास्ति ममास्ति घटरूपता। सर्वस्य सर्वमस्तिः नानाभावात्मरूपकैः नानाभावैः समात्मानं जानन्नास्ते स्वयं शिवः चिद्व्यक्तिरूपकं नाना भेदभिन्नमनन्तकम्। तर्हि एवमेव कथं न स्यात् यदि शिव एव घटाध्यात्मना घटादिरूपं बिभ्रन् स्वयं स्वात्मानं जानाति स्वप्रकाशात्मत्वेन। यथा पुरा प्रोक्तं स्वप्रकाशात्मत्वम् एव सत्यत्वम्। स्वप्रकाशात्मत्वं यद्वा प्रकाशमानत्वं सत्यत्वम्। एवं शिव एव नानाभावे समात्मानं जानन्नास्ते स्वयं शिवः चिद्व्यक्तिरूपकं नाना भेदभिन्नम् अनन्तकम्। एवं सर्वेषु भावेषु सर्वसाम्ये व्यवस्थिते तेन सर्वगतं सर्वं शिवरूपं निरूपितम्। यतो मूलमेव स्पष्टं वर्तते। अस्य व्याख्यायाः आवश्यकता नास्ति। इदानीं प्रकरणम् उपसंहरन्नाः एवमिति एवं पूर्ववर्णनानुसारं सर्वेपि भावेषु सर्वसाम्ये व्यवस्थिते सिद्धान्तिते सर्वं सर्वगतं शिवरूपं च इति निरूपितम् अनेन प्रकरणेन इति शेषः। तथैव उक्तं स्पन्दनिर्णये। एवं सर्वेषु भावेषु सर्वसाम्ये व्यवस्थिते तेन सर्वगतं सर्वं शिवरूपं व्यवस्थितम्। ओम स्फटिकरजतवर्णं मौक्तिकीमक्षमालाम् अमृतकलशविद्यां ज्ञानमुद्रां कराग्रे दधतमुरगकक्षं चन्द्रचूडं त्रिनेत्रं विदितविविधभूषं दक्षिणामूर्तिमीडे दक्षिणामूर्तये तुभ्यं वटमूलनिवासिने ध्यानैकनिरताङ्गाय नमः रुद्राय शम्भवे। नारायण नारायण।